श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। अस्मद्गुरुभ्यो नमः, अस्मत्परमगुरुभ्यो नमः, अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः, अस्मद्गुरुपरम्परायै नमो नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। स्वधर्मज्ञानवैराग्यसाध्यभक्त्येकगोचरः नारायणः परं ब्रह्म गीताशास्त्रे समीरितः। ज्ञानकर्मात्मिके निष्ठे योगलक्ष्ये सुसंस्कृते आत्मानुभूतिसिद्ध्यर्थे पूर्वषट्केन चोदिते मध्यमे भगवत्तत्त्वयाथात्म्यावाप्तिसिद्धये ज्ञानकर्माभिनिर्वर्त्यो भक्तियोगः प्रकीर्तितः। प्रधानपुरुषव्यक्तसर्वेश्वरविवेचनं कर्मधीर्भक्तिरित्यादिः पूर्वशेषोऽन्तिमोदितः। अस्थानस्नेहकारुण्यधर्माधर्मधियाकुलं पार्थं प्रपन्नमुद्दिश्य शास्त्रावतरणं कृतम्। यतिपतिबृढो यद्गीतानामदर्शयदञ्जसा निगमपरिषन्नेदीयां सन्निरामयमाशयम्। जननपदवीयातायातश्रमापहरान् धियं जनयतु समे देवः श्रीमान् धनञ्जयसारथिः। अनुचितपदवीभिश्चिन्तयित्वा प्रयातान्यलमलमतिमात्रत्रासचिन्ताविषादैः उपनिषदमुदारामुद्वमन् पाण्डवार्थं शरणमुपगतान्नस्त्रायसे त्रायते शार्ङ्गधन्वा। यत्पदाम्भोरुहध्यानविध्वस्ताशेषकल्मषः वस्तुतामुपयातोऽहं यामुनेयन्नमामि तम्। श्रियः पतिः निखिलहेयप्रत्यनीककल्याणैकतानः परं ब्रह्म पुरुषोत्तमो नारायणः स्वविषयं ज्ञानकर्मानुगृहीतं भक्तियोगमवतारयामास। इति यत् प्रधानं वाक्यं भाष्यकाराणां तदिदं व्याख्यानं कुर्वन् आचार्यः वेदान्तदेशिकः वेङ्कटनाथाचार्यः अस्य श्रियः पतिः इत्यादि ग्रन्थारम्भवाक्यस्य उपोद्घातमारचयति। अथ अभिमतपरदैवतस्य भगवतः इत्यारभ्य तत्र नारायणः परं ब्रह्म गीताशास्त्रे समीरितः इत्याकारकव्याख्याग्रन्थः यो वर्तते, व्याख्येयग्रन्थः यो वर्तते तदर्थानुसन्धानपुरस्सरं गीतायाः वेदान्त उदितम् इत्युक्तत्वात् पूर्ववृत्तत्वेन रूपेण उपनिषद् भागं स्वीकृत्य तेन सह गीतोपनिषदः सङ्गमनं करोति। अतः दर्शयन्ति पंचमवेदप्रतिपाद्यस्य भगवतो नारायणस्य प्राक्तन उदन्तं वेदान्तः वेदान्तोदितं प्राक्तन उदन्तं
गीतोपनिषदुपदेशेन संगमयति। गीतोपनिषदपि उपनिषदेव वेदस्य अन्तभागः यथा तथा पञ्चमवेदस्य अयमन्तभागः सारभूतः भागवः साक्षात् भगवत् स्वरूप प्रतिपाद्यम् इदं शास्त्रं गीताशास्त्रं। नारायणः परं ब्रह्म गीताशास्त्रे समीरितः इत्यतएव प्राचार्यैः यामुनाचार्यैः भणितम्। तदुपपादयन् वक्ति पश्यन्तु। शास्त्रप्रधानप्रतिपाद्यं च सप्रकारं दर्शयन् अग्रे पुनः समर्थयन् परमप्रयोजनं प्रकाशयन् समञ्जसयन् विषयव्यवस्थामुपस्थापयन् विरोधपरिहारमुपलक्षयन् यद् सौलभ्यातिशयमुद्घोषयन् उदाहरन् अग्रे गीतोपदेशदुपदेशेन संगमयति श्रियः पतिः इत्यादिना अवतारयामास इत्यन्तेन एकेन वाक्येन। अत्र अस्माभिः परमप्रयोजनं प्रकाशयन् इत्येतावत्पर्यन्तं पूर्ववर्गे आलोकितमासीत्। अपवर्गः मोक्षः प्रधान पुरुषार्थः तादृश प्रधान पुरुषार्थमेव एतत् अवापयति इति चेत् परमप्रयोजनमेव अवापयति इति चेत् तत्पूर्वतनं कनिष्ठं निकृष्टं च प्रयोजनादिकं धर्मार्थकामादिकं यद्वर्तते तत् न अवापयति वा? अवापयत्येव। यस्मात् चतुर्थपुरुषार्थावाप्तिः तस्मात् अन्यत् पुरुषार्थत्रय अवाप्तिस्तु सहज सुलभेनैव भवति। अतः चतुर्वर्गोपायबोधात्मकत्वम् अस्य शास्त्रस्य चतुर्वर्गस्यापि मम पुरुषार्थ चतुष्टयस्यापि प्राप्तौ इदं शास्त्रम् उपायभूतं भवति, साधनभूतं भवति। तदग्रे शंकरादिपक्षे समञ्जसयन् शास्त्रारंभं समञ्जसयन्। शंकरादिपक्षे शास्त्रोपदेशः एव न संभवति। अतएव वेदान्तशास्त्र उपपादनवेलायां जन्मादिसूत्रव्याख्यानावसरे जिज्ञासाधिकरणव्याख्यानावसरे उपपादयन्ति। सप्तविध अनुपपत्तिं दर्शयन्ति। तत्र शास्त्रारम्भानुपपत्तिः इति प्रथमा अनुपपत्तिः एव। शास्त्रम् आरब्धुमेव ते न शक्नुवन्ति अद्वैतिनः। शाङ्करादिपक्षे शास्त्रारम्भाद्यनुपपत्तिः, स्वपक्षे शास्त्रारम्भं समञ्जसं भवति। कथं? शास्त्रोपदेशाद्यनुकूल जीव परमात्मा पारमार्थिक भेदादिकथनेन। यदा अहम अन्यः परमात्मा उत्कृष्टः परमपुरुषः मत्तः परः मत्तः अन्यः अहम तदीयः दासः जीव परमात्मनोः भेदः अस्माभिः अंगीकृतः। परमार्थरूपेणापि सः भेदः अंगीक्रियते, केवलम् अत्रैव इति न। मोक्षलोकेपि एषः जीवः परमपुरुषात् भिन्नरूपेण स्थित्वा एव
दास दास दासानुदासः भूत्वा एव एषः जीवः मुक्तः परमपुरुषं नित्यम् अनुभुङ्क्ते सततम् अनुभुङ्क्ते इति अस्माभिः लोकान्तरेऽपि परमपुरुषानुभवः परमपुरुषात् भिन्नरूपेणैव अवस्थाय एषः अनुभुक्ते इत्यङ्गीकारात् अस्माभिः शास्त्रम् उपादाय तदुपदेशः तस्य आरम्भः तदनुगुणत्वेन रूपेण उपासनादिकं तदनुगुणत्वेन रूपेण शास्त्रोदितक्रमेण अनुष्ठानादिकं सर्वं कर्तुम् अस्मत्सिद्धान्ते आनुकूल्यं वर्तते, परन्तु शाङ्करादिपक्षे परमार्थरूपेण अद्वैत अङ्गीकारात् ऐकात्म्याङ्गीकारात् परमपुरुषेण सह अयम् अभिन्नः एकमेव तत्त्वं, जीवतत्त्वमपि नास्ति, मायातत्त्वमपि नास्ति। अद्वैतभावस्य अङ्गीकारात् ऐक्यरूपात्मकत्वस्यैव अङ्गीकारात् एकः अयं परमपुरुषेण सह एकः अयं कस्य उपासनं करोति, कस्य अनुभूतिं प्राप्नोति। शास्त्रस्य आरम्भः अपि सर्वथा अनुचितः, अभेदस्यैव अङ्गीकारात्। अस्माकं तु भेदसिद्धान्तः परमपुरुषार्थरूपेणापि भेदः एव अस्माभिः अङ्गीक्रियते। पारमार्थिकभेदादिकथनेन शास्त्रारम्भं समञ्जसं भवति, शास्त्रारम्भः समञ्जसो भवति इति समञ्जसयन् सम्यक् अन्वितो भवति इति दर्शयन् तन्मते सम्यक् अन्वितं न भवति इत्यपि दर्शयन् उपपादयति भक्तियोगम् अवतारयामास। कारणशोधकोपासन भेदादि घटकवचसां सर्वेषां मुख्यतां ख्यापयन्। ते तु भेदवाक्यानाम् अमुख्यत्वम् अभेदवाक्यानां मुख्यत्वम् उपपादयन्ति। केचन तु भेदवाक्यानामेव मुख्यत्वम् अभेदवाक्यानाम् अमुख्यत्वम् इति उपपादयन्ति। परन्तु वयं घटकश्रुत्याधारेण भेदवाक्यमपि मुख्यम् अभेदवाक्यमपि मुख्यम् इति उभयोः मुख्यत्वं वेदे एकस्मिन् भागे गौणत्वपरिस्थितिः अस्मत्सिद्धान्तेन भवति। गौणम् इति चेत् अमुख्यम् इत्यर्थः। तर्हि वेदवाक्ये एव प्रामाण्यविषये न्यूनता बुद्धिः इति खलु भवेत्। सर्वं वाक्यं मुख्यम्, भेदवाक्यमपि मुख्यम् अभेदवाक्यमपि मुख्यम्। उभयोः मुख्यत्वं कथं साध्यते इति चेत् घटकश्रुतिम् उपादाय साध्यते। भेदाभेदवाक्ययोः शरीरशरीरिभावबोधकवाक्यानि यानि घटकश्रुतिरूपेण वर्तन्ते तानि अस्मत्कृते भेदोऽपि सम्भवति अभेदोऽपि सम्भवति शरीरशरीरिभावेन इति तु अवगमयति। लोकेऽपि वयं जीवात्मानः एतस्मात् शरीरात् पाञ्चभौतिकात् मायामयात् भिन्नः एव अयं जीवः, तथापि शरीरेण सहितमेव माम् अहम् इत्येवं रूपेण अहं प्रयोगादिकं करोमि। शरीरशरीरिभावेन उभयोः भेदे सत्यपि
अभेदेन एतस्य शरीरविशिष्टस्य अस्य जीवस्य उपपादनं यथा लोके भवति तथा अभेदवाक्यानि अतः अभेदवाक्यमपि भेदवाक्यस्य यावन्मुख्यत्वं तावन्मुख्यत्वं गौणं न भवत्येव। अतः स्पष्टयन्ति यद् पश्यतु कारणशोधक उपासन भेदाभेद घटकवचसां कारणवाक्यानि शोधकवाक्यानि एतत् सर्वम् उपादाय भेदाभेदयोः वाक्ययोः घटनं कुर्मः। अतः सर्वेषामेव मुख्यत्वं भवति। अतः तादृशं मुख्यत्वमपि ख्यापयति उपपादयति ख्यापयन् गुणतनुजनि विभव विहरणादि विधि निषेध उपनिषदाम् अल्पश्रुत कुमति विहत प्रतारण कृत कलह कूलंकषां विषय व्यवस्थामुपस्थापयन्। श्रुतिषु परमपुरुषस्य गुणबोधकानि वाक्यानि बहूनि वर्तन्ते। परमपुरुषस्य वैभवप्रतिपादकानि वाक्यानि सः निराकारः निर्गुणः इत्येवं रूपेण उपपाद्यते चेत् तदानीं तानि वाक्यानि अमुख्यानि भवन्ति। केवलम् एतत् प्रपञ्चवेलायामेव भवति। पारमार्थिकरूपेण एते गुणाः न भवन्ति, एते वैभवाः विभवाः ऐश्वर्यादिकम् एतत् किमपि न भवति इत्येव खलु ते उपपादयन्ति। तदानीं तानि श्रुतिवाक्यानि अमुख्यानि गौणानि निरर्थकानि इति खलु भवेत्। परन्तु वाक्यं तु श्रुतिवाक्यम्। श्रुतिवाक्यम् उपपादयति चेत् तत् सत्यमेव उपपादयति, तथ्यमेव उपपादयति, विद्यमानमेव यथार्थमेव उपपादयति। अयथार्थं तु कदापि न। अतः पश्यन्तु परमपुरुषस्य गुणोपपादकवाक्यं तनुः नाम शरीरं शरीरोपपादकवाक्यं तस्य उत्पत्तिः वैभवं विभवः तस्य परमपुरुषस्य विहरणं सः परमपुरुषः तस्माल्लोकात् अत्र आगत्य अन्तर्यामिरूपेण प्रत्येकस्मिन्नपि शरीरे प्रवेशं कृत्वा एतस्य नियमनं करोति। अन्तः प्रविष्टः शास्ता जनानां सर्वात्मा। कुत्रचित् विधिवाक्यं कुत्रचित् निषेधवाक्यं। विधि निषेध उपनिषदाम् अल्पश्रुत कुमति विहित प्रतारण कृत कलक ये परम एतेषां वाक्यानां विचार विषयक विमर्शनादिकं किञ्चिदेव शृण्वन्ति, अधिकं न चिन्तयन्ति। स्वकीय कुत्सितमत्या एव विचिन्तयित्वा एतत् सर्वं केवलम् एतल्लोके अपारमार्थिकरूपेण विद्यमानं, पारमार्थिकरूपेण एतत्तु न भवत्येव, एषः प्रपञ्चः न भवति, किमपि नास्ति। गुणादिकञ्च परमपुरुषस्य न भवति, निर्गुणः अयं, निराकारः अयं, निर्विभवः, ऐश्वर्यादिकं तदीयं किमपि न भवति। परमपुरुषः त्रिपाद्विभूतिः एकपाद्विभूतिः इत्यादि रूपेण यद् वयं श्रुत्यनुगुणम् उपपादयामः तत्सर्वमपि निराकुर्वन्ति।
एतत् सर्वं तु केवलम् अपारमार्थिकं परमार्थरूपेण न भवति अस्तीव भाति रज्जुसर्पभ्रमवत् शुक्तिका रजतभ्रमवत् प्रपञ्चोऽयं भ्रमरूपः अहं भवान् एषः तत् एतज्जगत् भवनं गृहं सर्वमपि भ्रमरूपम् इत्येवं रूपेणैव उपपादयन्ति सर्वं केवलम् अपारमार्थिकं पारमार्थिकं तु एकमेव तत् परं ब्रह्म इत्येवं रूपेण उपपादयन्तः एतत् सर्वमपि तिरस्कुर्वन्ति खलु ते अल्पश्रुताः कुमतयः अतः एतत् सर्वमपि नास्ति नास्ति इति तस्य सर्वस्यापि प्रतारणं कुर्वन्ति प्रतारणं कुर्वन्तः कलहम् उत्पादयन्ति सर्वेपि वयं तत्तादृश अद्वैतस्वभावादिकम् उपपादनादिकं श्रुत्वा कलुषिताः भवामः अन्तःकलहे एव स्थिताः भवामः सर्वं तु अस्ति अनुभवामः अस्मत्कर्मानुगुणं सर्वं केवलम् अपारमार्थिकम् इति कृत्वा भ्रमरूपम् इति कृत्वा सर्वं परित्यक्तव्यं किमपि नास्ति इति वक्तव्यम् एवं जगदेव कलुषितं कलहायितं भवति प्रतारणकृतकलहकूलङ्कषां विषयव्यवस्थाम् उपस्थापयन् कूलङ्कषरूपेण एतत् कूलमेव पूर्णरूपेण अंकुशेन तिरस्कृत्य एवं रूपेण एते यत् कलुषितं कुर्वन्ति तेषां विषये विषयव्यवस्थां करोति सर्वं वर्तते सर्वम् अस्मत् प्रारब्धानुगुणं भगवान् अस्मत् कृते अनुगृह्णाति परमपुरुषः अस्ति परमपुरुषः सगुणः साकारः सविभवः एतदपि विश्वं तदीयमेव वैभवं विभवादिकम् ऐश्वर्यादिकम् अहमपि तद्विभूतिभूतः मदीयमपि निखिलं तद्विभूतिभूतमेव अत एव सः परात्परः स एव मां नियमयति त्वामपि नियमयति तमपि नियमयति अचेतनवस्तुजातमपि निखिलं नियमयति तेन विना तृणमपि न चलति अतः प्रपञ्चभ्रमो नास्ति रज्जुसर्पभ्रमवत् अयं प्रपञ्चभ्रमः न अस्ति इदं निखिलमपि इति निखिलविषयव्यवस्थाम् उपस्थापयन् भक्तियोगमवतारयामास उपस्थापयन्नेव वक्ति श्रियःपतिः इत्यादिना परमपुरुषः श्रियःपतिः हेयप्रत्यनीकः समस्तकल्याणगुणाकरः हेयप्रत्यनीकत्वं कल्याणगुणाकरत्वं श्रियःपतित्वं किमपि परमपुरुषे नास्ति इति चेत् तत् केवलं चिन्मात्रं ज्ञानस्वरूपम् एकमात्रं तत्त्वं बिन्दुरूपं निराकारं बिन्दुरूपमित्यपि वक्तुं न शक्यते बिन्दुरपि एकः आकारो भवति प्रज्ञानघनं बिन्दुरूपम् इत्येवं रूपेण उपपादनीयं भवति खलु तत् सर्वथा योग्यं नास्ति श्रुतौ उक्तमेव निराकुर्मः चेत् परमपुरुषस्य
विभूति वैभवादिकं यत् श्रुतौ एव अभिहितं तदभिहितमेव परमपुरुषे नास्ति इति तन् निराकुर्मः चेत् तद्वाक्यस्य प्रामाण्यं कियदागतम्? प्रामाण्यं नास्ति इत्येव खलु। गौणं चेदपि गुणत्वं गौणत्वम् अमुख्यत्वम् इत्येव खलु अभूत्। तर्हि अस्मदादिवचस्तुल्यमेव तत् इति खलु भवति, वाक्तुल्यमेव खलु भवति। अयं परमपुरुषः अवाप्तसमस्तकामः तथापि लीलामात्रं निखिलव्यापारं करोति, सृष्टिस्थितिलयादिकं तदपि श्रुत्युक्तक्रमेण प्रतिपादयन् तदीयं विरोधं परिहरति। कुत्र? शारीरकद्वितीयाध्यायसिद्धम्। अवाप्तसमस्तकामोऽपि सः परमपुरुषः जगत् सृजति, जगद् रक्षति, जगद् विनाशयत्यपि तदपि लीलारूपेण, कर्मबद्धः न। तत्सर्वं विरोधपरिहारमुपलक्षयन् शारीरकद्वितीयाध्यायसिद्धं नाम शारीरकभाष्ये द्वितीयाध्याये यत् उपपादितं तदर्थमपि अत्र उपपाद्य अस्मत्कृते दर्शयति। जिज्ञास्य जगत्कारणपरब्रह्मभूतदेवताविशेषमपि सर्वशाखाप्रत्ययसामान्यविशेषादिन्यायैः त्रिमूर्तिसाम्योक्साम्यैक्योत्तीर्णव्यक्त्यन्तरत्वव्युदासेन निरूपिताकारं निर्दिशन्। अत्र निर्देशमपि करोति। त्रिमूर्तिसाम्यैक्योत्तीर्णव्यक्त्यन्तरत्वव्युदासेन। अयं विष्णुः त्रिमूर्तिसमानः न, त्रिमूर्त्युत्तीर्णः। रक्षणं करोति इति चेत् रक्षणार्थं विष्णुः, सृष्ट्यर्थं ब्रह्मा, लयार्थं शिवः, तर्हि परं ब्रह्म तु अन्यत् इत्येवं रूपेण उपपादयति चेत् तदपि न। सः परमपुरुषः परं ब्रह्म नारायणः स्वयं विष्णुः ब्रह्माणं चतुर्मुखं सृष्ट्वा तस्मै सृष्टिदायित्वं प्रदाय लयदायित्वं च रुद्राय दत्त्वा स्वयं रक्षणभरं निर्वहति मुख्यत्वात्। परमपुरुषः यद्यद् मुख्यं दायित्वं तत्सर्वं स्वहस्ते स्थापयति। यथा इदानीन्तनमन्त्रिमण्डले प्रधानमन्त्रिरूपेण विद्यमानः यन्मुख्यं दायित्वं तत् स्वहस्ते स्वसमीपे स्वसमीपस्थमन्त्रिणे एव प्रदाय तत्र पूर्णं स्वकीयं दायित्वं निर्वहति, नियन्त्रणं स्थापयति। एवं परमपुरुषः स्वसमीपे एव रक्षणं संस्थाप्य करोति। अतः अयं परं ब्रह्म पुरुषोत्तमः त्रिमूर्त्युत्तीर्णः न, त्रिमूर्त्यन्तर्हितः एव स्वयं एषः परमपुरुषः विष्णुः एव नारायणः। व्यक्त्यन्तरत्वव्युदासेन अयं विष्णुः, अयं परं ब्रह्म नारायणः त्रिमूर्त्यपेक्षया व्यक्त्यन्तरः इत्याकारकम् अर्थतत्त्वमपि व्युदासं करोति, दूरीकरोति। कथं? सर्वशाखाप्रत्ययन्यायादिकम् उपादाय जगत्कारणं परं ब्रह्म यत्
परम ब्रह्म एषः परमपुरुषः देवता विशेषोऽपि स्वयं देवता विशेषः परन्तु परम ब्रह्म सृष्टिस्थितिलय देवताः याः वर्तन्ते तन्मध्ये अन्यतमः अयं विष्णुः अयं विष्णुः एव नारायणः पुरुषोत्तमः परम ब्रह्म तत् कथमुपपाद्यते चेत् सामान्यविशेषन्यायेन सामान्यानां मध्ये समानरूपेण भवति समानरूपेण योऽयं वर्तते स एव तत्र मध्ये विद्यमानः विशिष्टः विशेषस्य निर्वहणमपि करोति मन्त्रिणां दृष्ट्या तु सर्वेपि समानाः परन्तु प्राधान्यं निर्वहति इति कृत्वा अयं प्रधानमन्त्री प्राधान्यं निर्वहति इति कृत्वा अयं विष्णुः अत एव अयं विष्णुः व्यापकरूपेण वर्तते तस्य व्याप्तिः चतुर्मुखेऽपि अस्ति तस्य व्याप्तिः परमशिवेऽपि अस्ति अतः तद्व्याप्त्यतिरिक्तः अयं विष्णुः न शिवव्याप्त्यतिरिक्तः अयं विष्णुः न सर्वव्यापकरूपेण विद्यमानः अणु रेणु तृण काष्ठादिषु सर्वत्रापि विभुरूपेण व्याप्य विद्यमानः सन् स्वयं मुख्यम् एकं दायित्वं निर्वहति अन्यदन्यस्मै यच्छति तथापि तत्र नियन्त्रणं तु अस्ति एव व्यापनात् विष्णुत्वात् अतः एतादृशम् अर्थतत्त्वमपि अत्र ख्यापयन् निर्दिशन् तत् कथं ज्ञायते पश्यन्तु सः वक्ति स्वयमेव बहुस्यां प्रजायेयेति अहमेव बहु भवामि नाम ब्रह्मरूपेण चतुर्मुखब्रह्मरूपेणापि अहमेव भवामि परमशिवरूपेणापि अहमेव भवामि भवद्रूपेणापि एतद्रूपेणापि तद्रूपेणापि सर्वस्वरूपेणापि अहमेव भवामि इत्येव खलु सः प्रतिज्ञां करोति तर्हि विष्णुरूपेण योऽयं वर्तते सः तस्मात् भिन्नः इत्येवं रूपेण उपपादयामः चेत् तर्हि तस्य विष्णोः विष्णुत्वमेव न साधितं भवति विष्णुत्वमेव अपगच्छति व्यापनाद् विष्णुत्वं तद्व्यापकत्वम् अस्ति चेदेव खलु चतुर्मुखे परमशिवे च तस्य व्याप्तिर्नास्ति इति चेत् तदानीं विष्णुत्वं कथम् अतः त्रिमूर्त्यन्तर्हितोऽयं विष्णुः त्रिमूर्त्यन्तर्हितोऽयं विष्णुः एव नारायणः त्रिमूर्त्यतिरिक्तः अयं परमपुरुषः परं ब्रह्म इत्येवं रूपेण यत् उपपादयन्ति तत्सर्वं निर्मूलम् इत्यपि निर्दिशन् इति संकल्पमारभ्य पश्यतु बहुस्यां प्रजायेयेति इति संकल्पमारभ्य सारथ्यचर्यापर्यन्तस्य सर्वस्य जगद्व्यापारस्य आश्रितार्थतया व्याजलाभमात्रादपि पुरुष परमपुरुषार्थभूतस्वात्मोपलम्भक अध्यात्मशास्त्रावतारण अवतरणादिना च सौलभ्यातिशयमुद्घोषयन् बहुस्यां प्रजायेय इति संकल्पेनैव बहु भवति सारथिरूपेणैव अहमेव रथरूपेण रथगत अश्वरूपेण भवद्रूपेण भवद्धनुर्रूपेण अस्त्रशस्त्रादिरूपेण परमपुरुषार्थभूतस्य परमात्मनः मम प्राप्तौ कारणभूतं किमिति चेत् अध्यात्मशास्त्रम् तदध्यात्मशास्त्रं केवलं भवन्तं व्याजं कृत्वा इत्यर्थः
नाम अर्जुनं तं व्याजलाभमात्रादपि परमपुरुषार्थभूत स्वात्मोपलम्भक अध्यात्मशास्त्रावतरणादिना परमपुरुषः केवलं किमपि व्याजमुपलभ्यते चेदलं झटिति परमसौलभ्येन परमकरुणामूर्तिः स्वकीयम् अध्यात्मशास्त्रम् अवतारयति। अवकाश ज्येष्ठाः भवन्ति खलु, गृहे ये परं ज्येष्ठाः भवन्ति ते सर्वदा पश्यन्तः अवकाशो लभ्यते चेत् लभ्यते चेत् अलं झटिति किमपि सदुपदेशं कुर्वन्ति। एतस्मिन् कार्ये एवमेव भवितव्यम्, एतदेव शास्त्रम्, एवमेव पूर्वजाः आसन्नित्येवं रूपेण उपपादयन्ति। तत् किमर्थमिति चेत् व्याजं यदा व्याजं भवति, व्याजो भवति, अवकाशो भवति, तदानीमेव उपदिष्टम् अन्तः प्रविशति। अतः परमपुरुषः अपि व्याजनिरीक्षां करोति। अवकाशः कदा भवेत् मत्कृते? यथा आचार्याः पूर्वाचार्याः सर्वेपि उपदेशार्थं सिद्धाः, कदा अस्मत्कृते शुश्रूषवो भूत्वा एते आगच्छेयुः इति निरीक्षमाणाः एव भवन्ति। अवकाशो लभ्यते चेदलं झटिति उपदेशस्य आरम्भं कुर्वन्ति। कदाचित् सः शृण्वन् वर्तते उत न इत्यपि न पश्यन्ति। अस्माकं कर्तव्यं वक्तव्यं, वदामः इत्युपदिशन्ति। एवं परमपुरुषः व्याजमात्रेणैव केवलं एषः अर्जुनः लब्धः, तत्कृते इदानीम् अस्मिन् युद्धे कथमपि प्रोत्साहनं देयं, तत्तु अध्यात्मशास्त्रेण विना न भवितुमर्हति। अतः इदानीम् अध्यात्मशास्त्रम् अवतारणीयमेव इति विनिश्चित्य तदुपदेशव्याजेन एतत् शास्त्रं कथं युद्धक्षेत्रे उद्घोषणं कर्तुम् आरब्धवान्। उच्चैः उद्घुष्य कथयति शास्त्रमिदम्। अत एव ये परम् अध्यात्मविदुत्तमाः द्रोणभीष्मप्रमुखाः ते तत्र उपदिष्टं शास्त्रम् अवगन्तुं शक्ताः अभवन्। सर्वे तु शक्ताः न भवन्त्येव। बहुत्र कथाकालक्षेपादिकं भवति, सर्वे जानन्ति वा न? ये केचन सत्त्वगुणपरिपूर्णाः भवन्ति, येषाम् उपरि परमपुरुषस्य अनुग्रहविशेषो भवति, ते एव ज्ञातुं प्रभवन्ति, ते एव शृण्वन्ति, ते एव उपविशन्ति, ते एव अवगन्तुमपि प्रभवन्ति, सर्वे तु न। उभयोः सेनयोर्मध्ये असङ्ख्याः आसन्, सर्वे तु ज्ञातुं शक्ताः नाभवन्, यद्यपि केचन एव। परन्तु परमपुरुषस्य परमसौलभ्यं सौलभ्यातिशयेन अयम् उद्घोषणं कर्तुम् आरब्धवान्। एवम् उद्घोषयन् प्राप्यत्व उपास्यत्व एकान्त परत्व सौलभ्य स्थापनौपैक गुणवर्गद्वये जगत्पतित्व सर्वज्ञत्व सर्वशक्तित्व सर्वेश्वरत्वादिकं परमकारणत्व कारुणिकत्व शुभाश्रयत्व आश्रितार्थावतारत्व विरोधि निरसनशीलत्व सेचनशीलत्व आसेचनक
दर्शनत्वादिकञ्च उदाहरन् यशः परमप्राप्यः परमपुरुषः एकान्तिकत्वमपेक्षितम् एकः अन्तः भवति चेदेव सः प्राप्तुं शक्तो भवति सः प्राप्यः परमपुरुषः सुलभः तस्य सौलभ्य इत्यादिभिः उपासन औपैकगुणः एवं तस्यैव परमपुरुषस्य परमात्मनः सर्वज्ञत्वं सर्वेश्वरत्वं सर्वशक्तित्वम् इदं सर्वमपि गीतायां समुपदर्शयति तदेव अत्र उपपादितं स्वोचितविविधविचित्रानन्तभोग्यभोगोपकरणादिकं सर्वस्यापि अयं परमपुरुषः पूर्णरूपेण कारणरूपेण विद्यमानः सर्वस्य सृष्टिस्थितिलयादिषु परमकारणरूपेण विद्यमानः अयं परमपुरुषः इदं सृष्टिस्थितिलयादिकं निखिलमपि तत्कृते लीलारूपेण भवति वैभवपरिपूर्तियुक्तत्वेन रूपेण परमपुरुषस्य तस्य कारणत्वादिकं निखिलमपि सर्वेश्वरत्वादिकं शास्त्रोक्तक्रमेण ख्यापयन् इत्यर्थः सोदाहरणं तदपि पूतना शकट यमलार्जुनादि अस्ति खलु तेषाम् एवञ्च सौशील्यादिकं उपादनीयम् अक्रूरमालाकारादीन् परमभागवतान् कृत्वा इति तत्रापि उदाहरणम् इति सोदाहरणं दर्शयन् विरोधिनः आयन्ति चेत् सः परमपुरुषः विरोधिनिरसनं करोति विरोधिनिरसनं तस्य शीलं स्वभावः भक्तः तत्कृते विरोधो भवति चेत् झटिति तस्य निरसनार्थं सः स्वयम् उद्युक्तः समागच्छति द्रौपदी वस्त्रापहरणकाले समागतवान् गजेन्द्रपरिरक्षणार्थं समागतवान् ये परं निष्ठाः तेषां कृते सः परमपुरुषः स्वीयं सौलभ्यातिशयं दर्शयति भागवतान् परमभागवतान् करोति यथा अक्रूरमालाकारादीन् भागवत यद्यपि भक्तियोगे विद्यमानाः एव ते तान् परमभागवतान् कृत्वा यदा च स्वदर्शनसुखं तेभ्यः प्रयच्छति तदानीं ते भक्ताः परमभक्ताः एव खलु भवन्ति सर्वं सोदाहरणं दर्शयन् आचार्यः भगवद् रामानुजः गीतोपनिषदिदं गीताशास्त्रं गीतोपनिषद्रूपेण विद्यमानं यथा वेदान्तरूपेण विद्यमाना उपनिषद् वर्तते तेन सह तेन उपनिषच्छास्त्रेण सह इदं तुल्यं समानं तदग्रिमः एव अयं भागः तदुक्तार्थाः एव अत्र सम्यक् सङ्गमिताः वर्तन्ते इति दर्शयितुमेव वेदान्तोदितं भक्तियोगम् अवतारयामास यथा वेदान्ते अहं विषयः तथा अत्रापि अहमेव विषयः स्वविषयं भक्तियोगम् तत्रापि ज्ञानकर्मानुगृहीता एव भक्तिः उपपाद्यते अत्रापि ज्ञानकर्मानुगृहीता भक्तिरेव उपपाद्यते अतः उभयोर्विषयभेदोऽपि नास्ति विषयेऽपि ऐक्यता एव भगवतो नारायणस्य प्राक्तनमुदन्तं तस्य गीतोपनिषदा सह संगमनं गीतोपनिषदपि वेदोक्ता एव उपनिषत् योऽयं वेदः पञ्चमवेदः इत्येवं रूपेण प्रसिद्धः महाभारतम्
तेन सह संगमयति श्रियः पतिः इत्यारभ्य भक्तियोगमवतारयामास इति वेदान्तोदितं भक्तियोगम् अवतारयामास। तदग्रे वाक्यं तत्र चकार पाण्डवानां कुरूणां च युद्धे प्रारब्धे स भगवान् पुरुषोत्तमः सर्वेश्वरेश्वरो जगदुपकृतिमर्त्यः आश्रितवात्सल्यविवशः पार्थं रथिनम् आत्मानं च सारथिं सर्वलोकसाक्षिकं चकार तत्रेत्यादिना चकारेत्यन्तेन द्वितीयेन वाक्येन बुभुत्सोः धृतराष्ट्रस्य बुभुत्सा कस्य धृतराष्ट्रः स एव खलु पृच्छति। तत्र सारथिं सर्वलोकसाक्षिकं चकार आश्रितवात्सल्यविवशः जगदुपकृतिमर्त्यः सर्वेश्वरेश्वरः पुरुषोत्तमः पुरुषोत्तमः अयं परमपुरुषः। अतः समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत इति पृच्छति। किमकुर्वत इति पृच्छति तदानीमेव सः सम्यक् एतम् अंशं जानाति। प्रश्नः एव यदा शङ्का भवति तदानीमेव खलु भवति। का शङ्का? आस्माकीनः निहताः भवन्ति इति स्फुटरूपेण तत्कृते अवगतमेव। द्वितीयेन वाक्येन बुभुत्सोः बोद्धुमिच्छोः धृतराष्ट्रस्य अयम् अंशः ज्ञातः एव इति ज्ञायते। ज्ञात्वापि सर्वात्मना अन्धः धृतराष्ट्रः पृच्छति। किमर्थं पृच्छति? स्वपक्षस्य विजयो भवेत् तद्दृष्ट्या प्रश्नः। यथा इदानीन्तने काले कदाचित् वयं लोके एलेक्षन् इत्यादिकं पश्यामः तदानीं ज्ञायते एष एव जयं प्राप्नोति इति। तथापि कदाचित् अस्मत् कृते विद्यमान अस्मत् पक्षविषयक अभिमानविशेषो भवति तदानीं किमभूत् एतत् पक्षस्य जयो भवेदिति दृष्ट्या एव ज्ञातुम् इच्छया वारं वारं टीवी इत्यादीनाम् आलोकनम् एलेक्षन् रिजल्ट् समये। वस्तुतः वयं जानीमः ज्ञात्वापि अस्माभिः विचिन्तितपक्षस्य विजयबुभुत्सया एव वयं पुनः पुनः टीवी उद्घाट्य पश्यामः किमभूत्। एवं यशोपि सर्वात्मना अन्धः स्वपक्षबुभुत्सया जयबुभुत्सया विजयबुभुत्सया सुयोधनविजयबुभुत्सया तस्य विजयः भवेदिति ज्ञातं भवेत्। कथमपि अस्य जयः अभूत् इति तस्मात् उद्घोषणं कृतं भवेत् इति चिन्तयन्नेव सः सजयं पृच्छति। अतः ज्ञातांशः इत्यपि ज्ञायते। एवं ज्ञात्वापि शास्त्रोपोद्घातारम्भभूत प्रश्नसङ्गतिः शास्त्रस्य भक्तियोगस्य आरम्भार्थं प्रश्नः कः इति चेत् धृतराष्ट्रस्य प्रश्नः किमकुर्वत इति प्रश्नः। एलेक्षन् मध्ये किमभूत् इति प्रश्नः। मनसि तु अस्माभिः विचिन्तितपक्ष विजयबोधन इच्छया एव अयं प्रश्नः भवति।
तद्वत् अयमपि धृतराष्ट्रः अंशः यदि ज्ञातांशनिष्कर्षो वर्तते चेदपि प्रश्नं करोति। अग्रे तु अस्य शास्त्रस्य आरम्भे उपोद्घातप्रश्नः इत्यर्थः, आरम्भभूतप्रश्नः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। अत्र नाम अस्मिन् श्रियः पतिः इत्यारभ्य भक्तियोगमवतारयामास इत्यस्मिन् वाक्ये दिव्यात्मस्वरूपव्यतिरिक्तं समस्तस्यापि नारशब्दार्थतया विविच्य दर्शयन् तदयनं स्वरूपम् अन्यपदार्थतया उत्तरपदार्थतया वा समासद्वयेऽपि प्रधानभूतं प्रथमं निष्कृष्य दर्शयति श्रियः पतिः इत्यादिना। पूर्वं वाक्यमेकं वर्तते, एवं ज्ञात्वापि तृतीयेन वाक्येन तदेव उक्तं खलु, शास्त्रोपोद्घात आरम्भभूतप्रश्नः, तत् प्रश्नसङ्गतिः इति तदेव उक्तं। श्रियः पतिः इत्यादिना। श्लोकः विशेषज्ञप्तये भर्तुः अभिगम्यत्वसिद्धये समस्तमङ्गलाप्त्यै च प्रथमं श्रीरिहोदिता। एष नारायणः श्रीमान् क्षीरार्णवनिकेतनः नागपर्यङ्कमुत्सृज्य ह्यागतो मधुरां पुरीम्। अर्थो विष्णुरियं वाणी इत्यादिकमिह भाव्यं कतिपयहेयनिवर्तकतीर्थसेवादिव्युदासाय निखिलेति विशेषणं हेयशून्यत्वमर्थसिद्धं न हि परगतनिखिलहेयनिराकरणसमर्थः स्वगतं हेयं क्षमते। यद्वा हेयविरोधि स्वभावतया हेयशून्यमित्यर्थः तदा निखिलशब्दः सर्वाचिद्गतं विकारादिकं सर्वचिद्गतं क्लेशादिकं च संगृह्णाति। कुमतिपरिकल्पितमंशभेदेन अकल्याणस्पर्शमपाकर्तुम् अकल्याणस्पर्शमपाकर्तुं कल्याणैकतान इति। अतएव ज्ञानानन्दैकस्वरूपः इत्यनेन अपौनरुक्त्यम् अथवा सामान्यविशेषनिर्देशरूपत्वादपुनरुक्तिः। यद्वा कल्याणैकतानः कल्याणगुणानामेवाश्रयभूतः इति वक्ष्यमाणगुणप्रपञ्चस्य संग्रहः। अस्तु, अग्रिमे वर्गे आलोकयामः अत्र इत्यारभ्य। श्रीमते रामानुजाय नमः।